900 సంవత్సరాలకు పూర్వం పంగుణీ నెల ఉత్తర నక్షత్రం రోజు అమ్మ లక్ష్మీదేవి తిరునక్షత్రం శ్రీ లక్ష్మీ రంగనాథులు తమ దివ్య మంగళ విగ్రహంతో దర్శనం కటాక్షిస్తున్నారు ఆ దివ్య దంపతులతో జీవులందరికీ ప్రతినిధిగా శ్రీ భగవద్ రామానుజులు ఈ శరణాగతి గద్యాన్ని ఆశువుగా విన్నవించారు ప్రప్రథమంగా పురుషకార స్వరూపిణి అయిన శ్రీ మహాలక్ష్మిని శరణువేడి ఆమె స్వరూప గుణ వైభవాలను నోరారా కీర్తించారు తరువాత కళ్యాణ గుణధాముడైన పరంధాముని ఆభరణ ఆయుధ పరివారాలను స్మరించి ఆయన జగత్స్వామిత్వాన్ని ఆవిష్కరించారు స్వామి తండ్రి శ్రీమన్నారాయణ వైకుంఠనాథ నీవు కరుణాసముద్రుడం నీవు తప్ప వేరు శరణు లేదు నిన్నే నమ్మాను నీ చరణాలే శరణన్నాను నేను చేయరాని పనులు చేసినా చేయవలసినవి మానినా నీ విషయంలో కూడా అపచారాలు చేసినా నా ఈ శరణాగతిని చూసి అన్నింటినీ క్షమించు నన్ను రక్షించు ఎల్లవేళలా నీపైనే నా స్మృతి నిలిచేటట్లు చూడు చివరికి మరణ సమయంలో కూడా నిన్ను పిలవలేని తలవలేని నిస్సహాయత నన్ను ముంచెత్తే స్థితిలో కూడా ఇప్పుడు చేసే ఈ స్మరణమే అప్పుడు చేసినట్లుగా భావించు అనుగ్రహించు ఈ విన్నపాన్ని ఆ పరంధాముడు శ్రద్ధగా విన్నాడు తన ఆంతరంగిక భక్తుడైన శ్రీ రామానుజులతో హే రామానుజ అంతా నీవు కోరినట్లే జరుగుతుంది నీవు ద్వయమంత్రాన్ని విడవక అనుసంధానం చేస్తూ నిత్య కింకరుడవై ఉంటావు నా సేవలో తరిస్తావు పరమపదంలో నన్ను సేవిస్తావు నీవే కాదు నీ మార్గంలో ఇలా శరణాగతి చేసిన వారందరూ తరిస్తారు అందరికీ పరమపదంలో నిత్య కైంకర్యం లభిస్తుంది ఒక్కసారి నన్ను శరణు వేడిన వానికి నేను సర్వదా అభయమిచ్చి కాపాడుతా ఇది నా ప్రతిజ్ఞ అనే భగవంతుని వాగ్దానంతో ఈ శరణాగతి గద్యం ముగుస్తుంది రామానుజుల వారి సహస్రాబ్ది ఉత్సవాల సందర్భంగా భక్తి బంధురమైన మనస్సుతో శ్రీమతి డాక్టర్ కొత్తపల్లి వందన గారు వారి బృందం ఈ శరణాగతి గద్యానికి స్వరరచన చేసి సుమధుర గాత్రంతో అలపించి మనకు అందించారు మనం ఆలకిద్దాం అసంఖ్యేయ కళ్యాణ గుణగణాం పద్మవనాలయాం భగవతీం శ్రీయం దేవీం నిత్యానపాయినీం నిరవధ్యాం దేవదేవ దివ్యమహిషీం
अखिल जगन्मातरम् अस्मन्मातरम् अशरण्यशरण्याम् अनन्यशरणः शरणमहं प्रपद्ये। पारमार्थिक भगवच्चरणारविन्दयुगलैकान्तिकात्यन्तिक परभक्ति परज्ञान परमभक्तिकृत परिपूर्णानवरत नित्य विशदतमानन्य प्रयोजनानवधिकातिशय प्रिय भगवदनुभव जनितानवधिकातिशय प्रीतिकारिता शेषावस्थोचिता शेषशेषतैकरतिरूप नित्य कैङ्कर्य प्राप्त्यपेक्षया पारमार्थिकी भगवच्चरणारविन्द शरणागतिर्यथावस्थिता अविरता अस्तु मे अस्तु ते तयैव सर्वं सम्पत्स्यते। प्रत्यनीक कल्याणैकतान स्वेतर समस्त वस्तु विलक्षणानन्त ज्ञानानन्दैक स्वरूप स्वाभिमतानुरूपैक रूपाचिन्त्य दिव्याद्भुत नित्य निरवद्य निरतिशय उज्ज्वल्य सौन्दर्य सौगन्ध्य सौकुमार्य लावण्य यौवनाद्यनन्त गुणनिधि दिव्य रूप स्वाभाविकानवधिकातिशय ज्ञान बलैश्वर्य वीर्य शक्ति तेजस संशील्य वात्सल्य मार्दवार्जव सौहार्द साम्य कारुण्य माधुर्य गाम्भीर्य उदार्य चातुर्य स्थैर्य धैर्य शौर्य पराक्रम सत्य काम सत्य संकल्प कृतित्व कृतज्ञताद्य संखेय कल्याण गुण गणौघ महार्णव सोचित विविध विचित्रानन्ताश्चर्य नित्य निरवद्य निरतिशय सुगन्ध निरतिशय सुखस्पर्श निरतिशय उज्ज्वल्य किरीट मकुट चूडावतंस मकर कुण्डल ग्रैवेय कहार केयूर कटक श्रीवत्स कौस्तुभ मुक्ता दामोदर बन्धन पीताम्बर काञ्ची गुण नूपुराद्य परिमित दिव्य भूषण स्वानुरूपाचिन्त्य शक्ति शङ्ख चक्र गदाशिशार्ङ्गाद्य सङ्खेय नित्य निरवद्य निरतिशय कल्याण दिव्यायुध स्वाभिमत नित्य निरवद्यानुरूप स्वरूप रूप गुण विभवैश्वर्य शीलाद्यनवधिकातिशया सङ्खेय कल्याण गुण गण श्रीवल्लभ एवं भूत भूमि नीला नायक स्वच्छन्दानुवर्ति स्वरूप स्थिति प्रवृत्ति भेदाशेषशेषतैकरतिरूप नित्य निरवद्य निरतिशय ज्ञान क्रियैश्वर्याद्यनन्त कल्याण गुण गण शेषशेषाशन गरुड प्रमुख नाना विधानन्त परिजन परिचारिका परिचरित चरण युगल परमयोगि वाङ्मनसा परिच्छेद्य स्वरूप स्वभाव स्वाभिमत विविध विचित्रानन्त भोग्य भोगोपकरण भोगस्थान समृद्धानन्ताश्चर्यानन्त महाविभवानन्त परिमाण
श्री वैकुंठनाथ स्वसंकल्पानुविधाय स्वरूपस्थिति प्रवृत्ति स्वशेषतैक स्वभाव प्रकृति पुरुष कालात्मक विविध विचित्रानंत भोग्य भोक्तृवर्ग भोगोपकरण भोगस्थान रूप निखिल जगदुदय विभव लय लीला सत्य काम सत्य संकल्प परब्रह्म भूत पुरुषोत्तम महाविभूते श्रीमन्नारायण श्रीवैकुंठनाथ अपार कारुण्य सौशील्य वात्सल्य उदार्यैश्वर्य सौंदर्य महोदधे अनालोचित विशेषाशेष लोक शरण्य प्रणतातिहर आश्रित वात्सल्यैक जलधे अनवरत विदित निखिल भूत जात याधात्म्य अशेष चराचर भूत निखिल नियमन निरत अशेष चिदचिद्वस्तु शेषि भूत निखिल जगदाधार अखिल जगत् स्वामिन् अस्मत् स्वामिन् सत्यकाम सत्य संकल्प सकलेतर विलक्षण अर्धिकल्पक आपत्सख श्रीमन्नारायण अशरण्य शरण्य अनन्य शरणः त्वत्पादारविन्द युगलम् शरणमहम् प्रपद्ये अत्र द्वयम् पितरं मातरं दारान् पुत्रान् बन्धून् सखीन् गुरून् रत्नानि धनधान्यानि क्षेत्राणि च गृहाणि च सर्वधर्मांश्च संत्यज्य सर्वकामांश्च साक्षरान् लोक विक्रांत चरणो शरणं ते अव्रजं विभो त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च गुरुस्त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव त्वमेव सर्वं मम देव देव त्वमेव सर्वं मम देव देव पितासि लोकस्य चराचरस्य त्वमस्य पूज्यस्य गुरुर्गरीयान् न त्वत्समोऽस्ति अभ्यधिकः कुतोऽन्यः लोकत्रयेऽप्यप्रतिमप्रभाव तस्मात् प्रणम्य प्रणिधाय कायम् प्रसादये त्वामहमीशमीड्यम् पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियायार्हसि देव सोढु मनोवाक्कायैरनादिकाल प्रवृत्तानन्ता कृत्यकरण कृत्याकरण भगवदपचार
भागवतापचार असह्यापचार रूप नाना विधानन्तापचारान् आरब्धकार्यान् अनारब्धकार्यान् कृतान् क्रियमाणान् करिष्यमाणांश्च सर्वानशेषतः क्षमस्व अनादिकालप्रवृत्त विपरीत ज्ञानमात्मविषयम् कृत्स्न जगद्विषयम् च विपरीत वृत्तम् च अशेष विषयमद्यापि वर्तमानम् वर्तिष्यमाणम् च सर्वम् क्षमस्व मदीयानादि कर्म प्रवाह प्रवृत्ताम् भगवत्स्वरूपतिरोधानकरीम् विपरीत ज्ञान जननीम् स्वविषयायाश्च भोग्य बुद्धेर्जननीम् देहेन्द्रियत्वेन भोग्यत्वेन सूक्ष्मरूपेण चावस्थिताम् दैवीम् गुणमयीम् मायाम् दासभूतम् शरणागतोऽस्मि तवास्मि दासः इति वक्तारम् माम् तारय। तेषाम् ज्ञानी नित्ययुक्तः एक भक्तिर्विशिष्यते प्रियो हि ज्ञानिनोऽत्यर्थमहम् स च मम प्रियः उदाराः सर्व एवैते ज्ञानीत्वात्मैव मे मतम् आस्थितः स हि युक्तात्मा मामेवानुत्तमाम् गतिम् बहूनाम् जन्मनामन्ते ज्ञानवान् माम् प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः इति श्लोकत्रयोदितज्ञानिनम् माम् कुरुष्व। पुरुषः स परः पार्थ भक्त्या लभ्यस्त्वनन्यया भक्त्या त्वनन्यया शक्यः मद्भक्तिम् लभते पराम् इति स्थानत्रयोदित परभक्तियुक्तम् माम् कुरुष्व। परभक्तिपरज्ञानपरमभक्त्यैकस्वभावम् माम् कुरुष्व। परभक्तिपरज्ञानपरमभक्तिकृत परिपूर्णानवरत नित्यविशदतमानन्यप्रयोजनानवधिकातिशयप्रिय भगवदनुभवोऽहम् तथाविध भगवदनुभवजनितानवधिकातिशय प्रीतिकारिता शेषावस्थोचिता शेषशेषतैकरतिरूप नित्य किं करो भवानी। एवम् भूतमत्कैङ्कर्यप्राप्त्युपायतया अवक्लृप्तसमस्तवस्तुविहीनोऽपि अनन्ततद्विरोधिपापाक्रान्तोऽपि अनन्तमदपचारयुक्तोऽपि अनन्तमदीयापचारयुक्तोऽपि अनन्त असह्यापचारयुक्तोऽपि एतत्कार्यकारणभूतानादिविपरीताहङ्कारविमूढात्मस्वभावोऽपि
एतदुभयकार्यकारणभूतानादि विपरीतवासना सम्बद्ध्वापि एतदनुगुणप्रकृतिविशेष सम्बद्ध्वापि एतन्मूलाध्यात्मिकाधिभौतिकाधिदैविक सुखदुःखतथेतु तदितरोपेक्षणीय विषयानुभव ज्ञान संकोचरूपमच्चरणारविन्दयुगलैकान्तिक परभक्ति परज्ञान परमभक्ति विघ्न प्रतिहतोऽपि येन केनापि प्रकारेण द्वयवक्तात्वम् केवलम् मदीयैव दयया निःशेष विनष्ट सहेतुकमच्चरणारविन्दयुगलैकान्तिकात्यन्तिक परभक्ति परज्ञान परमभक्ति विघ्नः मत्प्रसाद लब्धमच्चरणारविन्दयुगलैकात्यन्तिक परभक्ति परज्ञान परमभक्तिः मत्प्रसादादेव साक्षात्कृत यथावस्थित मत्स्वरूपरूपगुणविभूतिलीलोपकरणविस्तारः अपरोक्षसिद्धमन्नियाम्यत मद्दास्यैकस्वभावात्मस्वरूपः मदेकानुभवः मद्दास्यैकप्रियः परिपूर्णानवरत नित्यविशदतमानन्यप्रयोजनानवधिकातिशयप्रियमदनुभवस्त्वम् तथाविधमदनुभवजनितानवधिकातिशयप्रीतिकारिताशेषावस्थोचिताशेषशेषतैकरतिरूप नित्यकिङ्करो भव एवम् भूतोऽसि आध्यात्मिकाधिभौतिकाधिदैविक दुःखविघ्नगन्धरहितस्त्वम् द्वयमर्थानुसन्धानेन सह सदैवम् वक्ता यावच्छरीरपातम् अत्रैव श्रीरङ्गे सुखमास्व शरीरपातसमये तु केवलम् मदीयैव दययाति प्रबुद्धो मामेवावलोकयन् अप्रच्युतपूर्वसंस्कारमनोरथः जीर्णमिव वस्त्रम् सुखेने माम् प्रकृतिम् स्थूलसूक्ष्मरूपाम् विसृज्य तदानीमेव मत्प्रसादलब्धमच्चरणारविन्दयुगलैकान्तिकात्यन्तिक परभक्ति परज्ञान परमभक्तिकृत परिपूर्णानवरत नित्यविशदतमानन्यप्रयोजनानवधिकातिशयप्रियमदनुभवस्त्वम् तथाविधमदनुभवजनितानवधिकातिशयप्रीतिकारिताशेषावस्थोचिताशेषशेषतैकरतिरूप नित्यकिङ्करो भविष्यसि मा ते भूदत्र संशयः अनृतम् नोक्तपूर्वम् मे न च वक्ष्ये कदाचन रामोद्विर्नाभिभाषते सकृदेव प्रपन्नाय तवास्मीति च याचते अभयम् सर्वभूतेभ्यो ददाम्येतद्व्रतम् मम सर्वधर्मान् परित्यज्य मामेकम् शरणम् व्रज अहम् त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इति मयैव ह्युक्तम् अतस्त्वम् तव तत्त्वतः मज्ज्ञानदर्शनप्राप्तिषु निःसंशयः सुखमास्वा
संशयः सुखमास्वाद। अन्त्यकाले स्मृतिर्यातु तव कैङ्कर्यकारिता तामेनां भगवन् अद्य क्रियमाणां कुरुष्व मे इति श्रीभगवद्रामानुजविरचितं शरणागतिगद्यम्। श्रीमते रामानुजाय नमः। श्रीमते रामानुजाय नमः। श्रीमते रामानुजाय नमः।